श्रीमद् वाल्मीकि रामायणं सुंदरकांडं त्रयोदशः सर्गः पुष्पक विमानान् निर्गतो हनुमान् विद्युद्वेगेन सर्वतो अन्विष्यापि अलब्ध सीता दर्शनस्तस्य विनाशमेव दर्शने हेतुत्वेनो वेनोत्प्रेक्षते जानक्य अनुपलब्धि रामे निवेदित निवेदिता निवेदिताप्यनेक प्रहार प्रहारणार्थं पादिको पादिकति विचिन्त्य प्रतिप्रयाणात् निवृत्तः प्रायोपवेशनं प्राणमोक्षणं रावणमारणं वा यावत् विचिन्तयति तावत् एकां वनवाटिकाम् अन्वेषितां निर्धार्य राम ताम् अन्वेष्टुम् उपक्रान्तः स्वोद्योग साफल्यम् आपादनार्थ पादनार्थं ऋषि देवगण ब्रह्मादि ब्रह्मादीन् प्रार्थयते विमानातु ससंक्रम्य प्राकारं हरियूतपः हनुमान् वेगवान् आसीत् यथा विद्युत्व अनांतरे धनांतरे संपरिक्रम्य हनुमान् रावणस्य निवेशनान् अदृष्ट्वा जानकीं सीताम् अब्रवीत् वचनं कपिः भूयिष्ठं लोलिता लंका रामस्य चरता प्रियं नहि पश्यामि वैदेहीं सीतां सर्वांगशोभनां प्लवनानि तटाकानि सरांसि सरितस्तथा नद्योत्नूपवनान् ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न च पश्यामि जानकीम् इह सम्पादिनात् सीता रावणस्य निवेशने आख्याता गृध्रराजेन न च सा दृश्यते न किं किं तु सीतात् वैदेही मैथिली जनकात्मजा उपतिष्ठेत विवशा रावणेन हृता बला क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिभ्यतो राममाबाणान् मन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पतिसिद्धनिषेविते मन्ये पतितमार्याता मार्याया हृदयं प्रेक्ष्य सागरं रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया उपर्युपरि सा नूनं सागरं क्रमतस्तदा विचेष्टमाना पतिता समुद्रे जनकात्मजा आहो क्षुद्रेण याच्छानेन रक्षन्ति शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिरसिते क्षणा अदुष्टा दृष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिभेक्षणं रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता हा रामलक्ष्मणेत्येवं हायोध्ये चेति मैथिली विलप्य बहुवैदेही न्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने मृषं लालप्यते बाला पञ्चरस्थेन सारिका जनकस्य कुले जाता रामपत्नी सुमध्यमा कथमुत्पल पत्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रनष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमं निवेद्यमाने दोषः स्याद्दोषः स्यादनि वेदने कथं नु खलु कर्तव्यं विपमं प्रतिभाति मे अस्मिन्नेवङ्गते कार्ये प्राप्तकालं क्षमं न क्षमं च किं भवेदिति मतिं भूयो हनुमान् प्रविचारयन्
यदि सीतामदृष्टाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति ममेदं लङ्घनं व्यर्थं सागरस्य भविष्यति प्रवेशश्चैव लङ्काया राक्षसानां च दर्शनं किं वा वक्ष्यति सुग्रीवो हरयो वापि सङ्गताः किष्किन्धामनुसम्प्राप्तं तौ वा दशरथात्मजो गत्वा तु यदि काकुत्स्थं वक्ष्यामि परुषं वचः न दृष्टेति मया सीता ततस्त्यक्ष्यति जीवितं परुषं दारुणं तीक्ष्णं क्रूरमिन्द्रियतापनं सीता निमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तं तु कृच्छ्रगतं दृष्ट्वा पच्छत्वगत मानसं वृषानुरक्त मो मेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् मृतान् समीक्ष्यात न भविष्यति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञ सत्यसन्दक्ष सुग्रीवः प्लवगातिपः रामं तथागतं दृष्ट्वा ततस्त्यक्ष्यति जीवितं दुर्मना व्यतिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमा त्यक्ष्यति जीवितम् वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वमागता राज्ञी तारापि न भविष्यति माता पित्रौ विनाशेन सुग्रीव व्यसनेन च कुमारो अपि अङ्गत तस्माद् विजागिष्यति जीवितं भर्तृजेन तु दुःखेन अमिभूता वनौकसः शिरांस्याभिहनि तलैर्मुष्टिभिरेव च सान्त्ववेनानुप्रशाने प्रदानेन मानेन च यशस्विना लालिता कपिनाथेन प्राणान् त्यक्ष्यन्ति वानराः नवनेषु न शैलेषु न निरोगेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः सपुत्रधारा सामात्या भर्तृव्यसनपीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेषु विषमेषु च विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमथोशस्त्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसां सोऽहं नैव गमिष्यामि किष्किन्धां नगरी मितः नहि भक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मस्य मय्य गच्छति चेहस्ते धर्मात्मानौ महारथौ आशयातौ धरिष्येते वानराश्च तरास्विनः हस्तादानो सुखादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि अदृष्ट्वा जनकात्मजाम् आगरानुपजे देशे बहुमूलफलोदके चितिं कृत्वा प्रवेक्ष्यामि समिद्धं मरणीसुतम् उपविष्टस्य वा सम्यग् ग्लिङ्गिनं साधयिष्यतः शरीरं भक्षयिष्यन्ति वायसा श्वापदानि च ऋषिभिर्दृष्टं निर्यानामिति न मे मतिः सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्राय मम सीतामपश्यतः तापसो मा भविष्यामि नियतो वृक्षमूलिकः नेतप्रतिगमिष्यामि तामदृष्ट्वा सितेक्षणाम्
यदि तु प्रतिगच्छामि सीता मनधिगम्य ताम् अंगद सहित सर्वै वानरैन वानरैन भविष्यति विनाशे बहवो दोषा जीवन प्राप्नोति बद्करम् भद्रकम् तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति संगमः एवं बहुविधं दुःखं मनसा धारयन् बहु नाद्य गच्छत् तदा पारं शोकस्य कपिकुञ्जरः ततो विक्रममासाद्य धैर्यवान् कपिकुञ्जरः रावणं वावदिष्यामि दशग्रीवं महाबलं काममस्तु हृता सीता प्रत्यार्चीर्णं भविष्यति अथवैनं सुमिक्षिप्य उपर्युपरि सागरं रामायोपहरिष्यामि पशुं पशुपतेरिव इति चिन्तासपापन्नः सीता मनदि गम्यतां ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां न पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पादि वचनाच्चापि रामं यद्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहेत् सर्ववानरान् इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येतुः सर्वे ते नरवानराः अशोकवनिका चापि महतीयं महाद्रुमा इमामधिगमिष्यामि नदीयं विचिता मया वसून् रुद्रांस्तथा दित्यान् अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा तु राक्षसेन् देवान् देवीम् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय सिद्धिमिव तपस्विने समुहूर्तमिव ज्ञात्वा चिन्ताविग्रतितेन्द्रियः उदतिष्ठन् महाबाहुर्हनुमान् मारुतात्मजः नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्र यमानिलेभ्यो नमोऽस्तु चन्द्राग्निमरुद्गणेभ्यः सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वा समालोक्य सोऽशोकवनिकाम् अप्रति अशोकवनिकां प्रति सगत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुला भविष्यति न वनाकुला अशोकवनिका पुण्या सर्वसंस्कार संस्कृता रक्षिणश्चात्र दिहिता नूनं रक्षन्ति पादपान् भगवानपि विश्वात्मा नातिक्षोभं प्रवायति संक्षिप्तोऽयं ममात्मा च रामार्ते रावणस्य च सिद्धिं दिशन्तु मे सर्वे देवा सर्षिगणांस्तिवः ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव तपस्विनः सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रवरुणः पादहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतस् सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्तेष् यदृष्टाः पति गोचराः तदुन्नसं पाण्डुरदन्त अम्रणं शुचिस्मिदम् पद्मपलाशलोचनं द्रक्ष्ये तदार्यावदनं कदा स्नहं प्रसन्नतारादि ताराधिपतुल्यवर्चनं वर्चसं क्षुद्रेण हीनेन नृशंसमूर्तिना
सुदारुणालङ्कृत वेषधारिणां बलाभिभूता ह्य बला तपस्विनी कथं नु मे दृष्टिपतेऽद्य सा भवेत्। इत्याश्रये श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे त्रयोदशः सर्गः।